नियतिकृतनियमरहिता साधैकमणिमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमा दधति भरति निर्मितिमादधति कवेन जयति। जयति। काव्यप्रकाशस्य पाठक्रमे इदानीं काव्यविशेषस्य निरूपणं जायमानमस्ति, यत्र काव्यस्य त्रयो भेदाः सम्पद्यन्ते। तत्र काव्यसामान्यम् अविधाय आचार्यमम्मटः तेषां त्रयाणां भेदानां निरूपणे इदानीं व्यापारं करोति। तत्र गते पाठे अस्माकं प्रथमकाव्यविशेषस्य उत्तमकाव्यस्य निरूपणं जातं, यत्र अस्माभिर्ज्ञातं यत् क्वचित् वाच्यार्थापेक्षया प्रथमं जायमानस्य आन्तरालिकस्य व्यङ्ग्यस्य प्राधान्यं यदि भवति, प्राधान्यं नाम चरमव्यङ्ग्योपस्कारकत्वरूपम्। अस्तु, प्राधान्यं नाम प्रधानव्यङ्ग्योपस्कारकत्वरूपं यत् प्राधान्यमस्ति, तत् प्राधान्यं यदि वाच्यापेक्षया तत् पश्चाद्भाविनः व्यङ्ग्यस्य भवति, तदा तत् काव्यं ध्वनिपदेन व्यपदिश्यते। तत्रापि वैयाकरणानाम् अयं व्यवहारः अस्माभिः आलङ्कारिकैः अत्र आनीयते। तर्हि कथं वयं व्यवहारसाम्यमत्र दर्शयामः? तत्र आचार्यमम्मटः एकां पङ्क्तिमवतारयति, यत् यथा प्रधानभूतव्यङ्ग्यव्यञ्जकस्य कृते वैयाकरणाः ध्वनीति व्यवहरन्ति, तो तेषां प्रधानव्यङ्ग्यः भवति स्फोटात्मकः नित्यः शब्दः, यः खलु अर्थमभिधत्ते। अतः अर्थाविधानयोग्यता नित्ये स्फोटात्मके शब्दे अस्त्यतः स शब्दः प्रधानं भवति। तमेव ब्रह्म इति आमनन्ति वैयाकरणाः। तस्य नित्यस्य स्फोटात्मकस्य शब्दस्य यः व्यञ्जको भवति, सः भवति वैखरीरूपः शब्दः, अर्थात् श्रूयमाणः शब्दः। अस्तु, तस्य श्रीहरिनारायण तस्य श्रूयमाणस्य शब्दस्य कृते वैयाकरणाः ध्वनीति व्यवहारं कुर्वन्ति। तथैव तेषां वैयाकरणानां मतम् अनुसर्तुं मतानुसारिणः ये सन्ति आलङ्कारिकाः आचार्याः, ते आचार्याः प्रधानभूतव्यङ्ग्यः, अत्र काव्ये तु अर्थः भवति व्यङ्ग्यार्थः, तस्य प्रधानभूतस्य व्यङ्ग्यार्थस्य व्यञ्जने क्षमम् अत्र शब्दार्थयुगलं भवति, न केवलं वैयाकरणानामेव शब्दः। अस्तु, अत्र शब्दार्थयुगलं प्रति ध्वनीति व्यवहारम् आलङ्कारिकाः व्यददुः, अर्थात् कृतवन्तः। अस्तु, एवं व्यवहारसाम्यमस्ति, न तु प्रमेयसाम्यम्। अस्तु, केवलं व्यवहारसाम्यमस्ति इति मनसि दृढं कुर्वन्तु, प्रमेयसाम्यं नास्ति। अस्तु, अद्य द्वितीयस्य काव्यविशेषस्य मध्यमकाव्यस्य निरूपणम् अस्माकं पाठविषयः अस्ति। तद्वयमद्य पठामः। तस्य लक्षणम् अस्ति अतादृशगुणीभूत व्यङ्ग्यं व्यङ्ग्ये तु मध्यमम्। न तादृक् अतादृक्, व्यंग्य का वैसा नहीं होना। तो न तादृक् अतादृक्, अतादृक् नाम यत्र पूर्वं अस्मात् काव्यात् पूर्वं यत् काव्यम् अभिहितं, तस्मिन् काव्ये व्यङ्ग्यस्य का स्थितिरस्ति कि यत्र वाच्यापेक्षया व्यङ्ग्यं प्रधानं भवति, तत् काव्यम् उत्तमं भवति। तो अत्र तादृक् पदेन व्यङ्ग्यस्य सा एव स्थितिः अत्र आयाति। हाँ,
यथा रामः दशरथपुत्रः, लक्ष्मणोऽपि तादृशः, तर्हि लक्ष्मणस्यापि दशरथपुत्रता आयाति खलु। पुनः एतद् वक्तव्यं न भवति कि रामः दशरथस्य पुत्रः, लक्ष्मणः दशरथस्य पुत्रः, एवं न वक्तव्यं भवति। रामः दशरथपुत्रः, लक्ष्मणोऽपि तादृशः, अर्थात् लक्ष्मणः अपि दशरथस्य पुत्रः। तथैव अत्र पश्यन्तु, आदौ उक्तं व्यङ्ग्यं यत्र वाच्यापेक्षया प्रधानं भवति तदा उत्तमं काव्यम्। इदानीं द्वितीये काव्यविशेषलक्षणे उच्यते यत्र अतादृक् व्यङ्ग्यं भवति। तो अतादृक् व्यङ्ग्यं नाम पूर्वं तादृक् व्यङ्ग्यस्य ज्ञानं भवतु। तादृक् व्यङ्ग्यं नाम किम्? अस्माकं बुद्धिस्थं किं व्यङ्ग्यमस्ति? अस्माकं बुद्धिस्थं व्यङ्ग्यमस्ति यद् व्यङ्ग्यं वाच्यापेक्षया प्रधानं भवति। तादृशं व्यङ्ग्यमत्र तादृक् पदेन अविधीयते। ऐसे व्यङ्ग्यार्थ का हमको यहाँ पर तादृक् शब्द से ज्ञान होगा, ठीक है। और अतादृक् माने वैसा व्यङ्ग्य का नहीं होना, अर्थात यत्र व्यङ्ग्यं वाच्यापेक्षया प्रधानं न भवति अपितु अप्रधानं भवति। अत्र वैपरीत्यम् अस्ति, नयर्थः। अस्तु, तो विरोधः यद् भवति खलु, विरोधः, अयमपि कश्चन नयर्थः भवति षट्सु नयर्थेषु। अत्र नयः अर्थः, अकारस्य प्रयोगः अस्ति खलु, अतादृशी। अकार का अर्थ क्या है? तो वही है नय समास। तो यहाँ पर नय का अर्थ क्या लेंगे हम? 6 अर्थों में से तो विरोध लेना है। तो अतादृशी अर्थात व्यंग्य का वैसा नहीं होना। व्यंग्य का कैसा नहीं होना? वाच्य की अपेक्षा प्रधान नहीं होना। तो कैसा होना? तो अगर हम विरोध अर्थ लेंगे यहाँ पर नय का, तो क्या होगा? अप्रधान होना अर्थ। तो अतादृशी व्यंग्ये सति, जब व्यंग्यार्थ वाच्य की अपेक्षा अप्रधान हो जाए, अर्थात वाच्य की ही प्रधानता हो, वाच्य का ही प्राधान्य हो, व्यंग्य का प्राधान्य न हो, सा स्थितिरत्र विषयी क्रियते गुणीभूत व्यंग्यस्य लक्षण रूपेण। तो अतादृशी एतत् सप्तम्यन्तं पदमस्ति। अस्तु, अतादृश इति प्रातिपदिकमस्ति। तस्य सप्तम्याः एकवचने अतादृशी, यतोहि भवन्तः जानन्ति हलन्तः शब्दानां तथा रूपाणि भवन्ति खलु, मनसि, जगति। अस्तु, तो अतादृशी अर्थात सप्तम्याः एकवचनस्य इदं रूपम्। इदानीम् अस्मिन् वाक्ये सप्तम्यैकवचने यत् पदम् अस्ति तस्य पदस्य इदं विशेषणपदम् अस्ति। तर्हि वयं पश्यामः व्यङ्ग्ये इति पदं सप्तम्याः एकवचने अस्ति। अतः अतादृशी इदं यत् पदमस्ति तत् व्यङ्ग्ये इति सप्तम्यन्तस्य पदस्य विशेषणम् अस्ति। तेन इदानीं विशेष्य विशेषणभावः भवति। कः अर्थः आयाति? वाच्य की अपेक्षा व्यंग्यार्थ के अप्रधान हो जाने पर। अस्तु, व्यंग्ये वाच्यापेक्षया अप्रधाने सति व्यंग्ये अतादृशी सति। अस्तु, किं भवति? मध्यमं भवति। तो तदेव बुधैः मध्यमं कथितम् इत्यादि प्रथम काव्य विशेष लक्षणादेव सर्वत्र क्रियापदादिकम् अध्याहार्यं भवति। अस्तु, तो इदं मध्यमं, किं मध्यमं? यत्र व्यङ्ग्ये अतादृशी सति, यत्र व्यङ्ग्यम् अतादृक् भवति, तो तादृशी व्यङ्ग्ये
सति मध्यमं काव्यं भवति। तदेव काव्यं, यत् काव्यं मध्यमम् अस्ति तदेव काव्यं बुधैः गुणीभूत व्यंग्यं कथितम् अस्तु। अर्थात मम्मटाचार्येण अभिमता संज्ञा अस्य काव्यस्य अस्ति मध्यमम् इति। प्राचीनानाम् अभिमता संज्ञा अस्ति गुणीभूत व्यंग्यम् इति। अयं तु विषयः अस्माभिः प्रागेव बोधितः, अतः अत्र संशयो मा भूत् भवतामस्तु। यत् अत्र त्रयाणामपि मम्मटाचार्येण अविहितानां कविभेदानां तिस्रः संज्ञा तु सन्ति एव मम्मटाचार्येण याः विहिताः, परन्तु तेषां प्राक्तनाचार्यैः विहिताः संज्ञाः अपि तिस्रः सन्ति। यथा उत्तमकाव्यस्य उत्तमकाव्यस्य अस्ति ध्वनिकाव्यं, मध्यमकाव्यस्य अस्ति गुणीभूतव्यङ्ग्यं काव्यम् अस्तु। अतादृशि इति पदस्य मीमांसां वृत्तिशास्त्रे आचार्यः विधत्ते। पश्यन्तु, अतादृशी अर्थात वाच्यात् अनतिशायिनी। यद्यपि पाठकाः अतादृशी पदेन अवगन्तुं शक्नुवन्ति, तथापि यत् पदम् अत्यन्तं काठिन्यं बिभ्रति खलु, तदेव तस्य अर्थ एव समाधेयो भवति, वक्तव्यो भवति इति मम्मटाचार्यस्य काचित् शैली अस्ति प्रमेयप्रतिपादनस्य। मम्मटाचार्यः तत्रैव शब्दं करोति यत्र अपेक्षाम् अनुभवति, है ना, लिखितुं। सर्वत्र मम्मटाचार्यस्य लेखनी न गच्छति अस्तु। यथा अत्र पश्यन्तु, केवलम् एकमेव पदं वृत्तौ स्फोरयति, अन्यत् न, तत्पदमस्ति अतादृशी। उसका क्या अभिप्राय है तो बता दिया भैया कि हमने अभी जो आपको बताया है कि वाच्य की अपेक्षा जब अतिशयी होगा व्यंग्यार्थ तो ध्वनि काव्य होगा, लेकिन अतादृशी अगर हम बोल देंगे तो क्या अर्थ हो जाएगा? तो कहते हैं वाच्य की अपेक्षा जहां पर व्यंग्यार्थ अनतिशयी होता है, अर्थात वाच्य की अपेक्षा जहां व्यंग्यार्थ चमत्कार जनक नहीं होता अथवा चरम व्यंग्य का उपस्कारक नहीं होता, ऐसे व्यंग्य के होने पर उस काव्य को हम क्या कहते हैं? गुणीभूत व्यंग्यम काव्यम अथवा मध्यमम काव्यम अस्तु। अस्यापि उदाहरणं दर्शयत्याचार्यः, तद् पश्यामः। यथा ग्राम तरुणं तरुण्या नववञ्जुलमञ्जरी सनाथकरम् पश्यन्त्या भवति मुहुर्नितरां मलिना मुखच्छाया। अत्र वृत्तान्तः कः अस्ति तदिदानीं परिचिनुयुः वृत्तान्तं। काचित् नायिका अस्ति, या नायकाय संकेतस्थानं कालं च अदात्, है न? उसने बोला कि हम इतने बजे इस जगह पर मिलेंगे, है? संकेत स्थानस्यापि चयनं सा एव अकार्षीत्, संकेत कालमपि सा एव निश्चितवती, उसने ही दोनों किए। फिर भी क्या हुआ? नायकस्तु यथा कालं तत्स्थानं प्रापत्, समागच्छत्, परंतु नायिका व्यापारांतर वशात तत्र गंतुम व्यस्मरत, भूल गई वहां पर जाना उस समय में, ठीक है। तो नायकः बहुधा प्रतीक्षां कृत्वा, बहुकालं यावत् प्रतीक्षां कृत्वा निश्चितवान् यत् सा इदानीं नागमिष्यति, यतः मया इतः गन्तव्यमेव, सूर्यास्तोऽपि भवति, है ना। पूरा दिन बैठ लिया उसकी प्रतीक्षा में, अब बैठना उचित नहीं है। तो तस्मात् स्थानात् एकां मंजरीं स्वीकरोति, नववञ्जुल मंजरीं, अशोकवृक्षस्य मंजरीम् एकां स्वीकरोति, नाम क्रीडार्थं स्वीकरोति, अथवा तस्याः गृहस्य पुरतः गच्छन् तां दर्शयिष्यामि कि पश्य एतत् अहं तत्र गतवान्, तस्य परिचायकमस्ति, ये प्रमाण है कि मैं वहां पे गया था, क्योंकि उस स्थान के अतिरिक्त कहीं पर भी ये अशोक का पेड़ नहीं है।
तो त्वम् एवमपि न वक्तुं शक्नोषि यत् मिथ्या वदसि त्वं तत्र न गतवान। ऐसा भी नहीं बोल सकती हो, नायिका से बोल रहा है। ये सोच करके उसने उस अशोक की मंजरी को तोड़ लिया। ठीक है। अयम वृत्तान्तः अस्ति। इदानीं तस्मात् स्थानात् आगच्छन्नयं ये नवमञ्जुलस्य मञ्जरीं हस्ते वलयी करोति, घुमा रहा है, ऐसा ऐसा घुमाते हुए आ रहा है। पुनः तस्य स्थानस्य नायकस्य गृहस्य च मध्ये नायिकायाः गृहमस्ति। अतः नायकः नायिकायाः गृहस्य पुरतः गच्छन् तथैव कुर्वन् गच्छति। तथा कुर्वाणं नायकं दृष्ट्वा नायिका उपरि अस्ति इदानीं प्रासादे। तस्मादेव तं नायकं तथा कुर्वाणं गच्छन्तं पश्यति। पश्यन्त्याश्च तस्याः मुखम मलिनम भवति, दुखी हो जाती है बेचारी। अरे ये क्या हो गया पाप हमसे, हमने तो इस बेचारे का पूरे दिन ही खराब कर दिया। अयम मया उक्तः अत्र आगन्तुम अस्मिन् काले च आगन्तुम परन्तु अहम तत्र गन्तुम व्यस्मरम्। तो अनेन ज्ञानेन सा मलिन वदना जायते। अस्तु, उसका जो मुख है वो मलिन हो रहा है। दुख होता है ना आपको भी कभी, आत्मग्लानि होती है ना जब आप किसी के समय के नाश का हेतु बनते हैं। हाँ, आपने किसी को कहा कि हम आएंगे इस समय पर और आप पहुंच रहे हैं 4 घंटे बाद, वो व्यक्ति वहां पहुंच गया है। हैं, હું અહીં ઊભો છું 4 કલાકથી, हैं, मैं आयो छे। तो एवं किं भवति, अहमपि भोः भाषाम् अत्र अधीये। तत्र किं भवति, यदि वयं कस्यचित् जनस्य कालनाशकस्य हेतवः यदि वयं भवामः तदा अस्माकम् आत्मग्लानिर्भवति। सा एव आत्मग्लानिः इदानीं नायिकायां भवति। तेन अस्याः मुखं मलिनं जायते। अस्तु, तथैव वाक्यार्थः अस्ति। इदानीं प्रतिपदं पद्यं पठामः। ग्रामतरुणं तरुण्या नवमञ्जुलमञ्जरीसनाथकरं पश्यन्त्या भवति मुहुर्नितरां मलिना मुखच्छाया। भवतीति क्रियापदमस्ति। तेन इदं सिद्धं यत् अस्मिन् वाक्ये किमपि कर्म न स्यात्, यतो हि भूधातुः अकर्मकः अस्ति। अतः मुखच्छाया मलिना भवति इति वाक्यं निर्मितं भवति। यतो हि एकमेव पदं प्रथमायाम् अस्ति अत्र, मलिना भवति। तस्य विशेषणम् अस्ति मुखच्छाया, विशेष्यमस्ति मुखच्छाया। अस्तु, तर्हि इदमत्र कर्तृपदमस्ति कि जो मुख की छाया है वह मलिन हो रही है। इदानीं मुखच्छाया मलिना भवति। सहजम् इदानीं तथा मनः भवत्यस्माकं, कस्य मुखच्छाया मलिना भवति, किसकी? तदा तरुण्याः, तरुणी या अस्ति, युवती या अस्ति नायिका रमणी, तस्याः तरुण्याः मुखच्छाया मलिना भवति। षष्ठ्यन्तं पदमस्ति तरुण्याः। ठीक है, कि उस कोई तरुणी है, जवान स्त्री है, उसके मुख की छाया मलिन हो रही है। तो किमर्थं तत्र तस्याः मुखच्छाया मलिना भवति, कारणं किमस्ति? तो पश्यन्त्याः, बोले कुछ देख रही है वो। तर्हि तेन किं, दर्शनं तु भवत्येव। चाक्षुषं प्रत्यक्षं तस्माकं जायते एव। तेन अस्माकं मालिन्य भावस्य किं कारणं? उससे हमारी मलिनता क्यों होनी चाहिए? तो कहते हैं नहीं नहीं, जिस किसी को नहीं देख रही है, ग्राम तरुणम तरुण्याः, ग्राम तरुणम पश्यन्त्याः। इदानीं ग्राम तरुणम इति यत् पदमस्ति तत् कर्मपदमस्ति, परन्तु मया उक्तं खलु मंगलपद्ये यत् क्वचित् अकर्मक धातु क्रियापदस्थलेपि कर्मपदस्य प्रयोगः भवति, परन्तु तत् कर्म धात्वन्तरे माने अन्यस्य धातोः व्यापारे अन्वयं प्राप्नोति। अस्तु, तस्य कर्मणः अन्वयः अन्यस्मिन् व्यापारे भवति। यथा निर्मितिम् आदधति
इत्यत्र निर्मितिम् इति कर्मणः अन्वयः आङ्गुप्सर्गपूर्वक धा धातोः व्यापारे अस्ति, न तु जयति इत्यर्थ इति व्यापारे। तथैव अत्रापि ग्रामतरुणम् इति कर्मणः अन्वयः भवति इत्यत्र न भवति, यतोहि सः धातुस्तु अकर्मकः भूधातुः। अतः कुत्र तु दृशेर प्रेक्षणे धातोः शत्रन्तं प्रयोगमस्ति पश्यन्ति, है ना? तस्य स्त्रियां षष्ठ्याः एकवचने रूपं भवति पश्यन्त्याः, देखती हुई ऐसा अर्थ करेंगे। देखती हुई नायिका के मुख की छाया, तो किसको देखते हुए, देखती हुई? तदा उच्यते ग्राम तरुणं पश्यन्त्याः। तो ग्राम तरुणम् इति यत् कर्म अस्ति तत् कर्म दृश धात्वर्थ व्यापारे अन्वयं लभते। अस्तु, किसको देख रही है नायिका? तो ग्राम तरुणं। भोः ग्राम तरुण विषयक दर्शनेन अस्याः मुखच्छाया मलिना भवति इति तु न बोद्धुं शक्यते। ग्राम तरुणं तथा अस्ति वा यत् यं दृष्ट्वा सर्वेषां मुखच्छाया मलिना भवति, तादृशः ग्राम तरुणः अस्ति वा? न, तथा नास्ति। तो अन्यत् किमस्ति? तदा उच्यते ग्रामतरुणोऽपि सामान्यः नास्ति। नववञ्जुल, इदानीं ग्रामतरुणस्य विशेषणमस्ति, पश्यन्तु। नववञ्जुलमञ्जरी सनाथकरः अस्ति, अतः नववञ्जुलमञ्जरी सनाथकरं ग्रामतरुणं पश्यन्त्याः अस्याः तरुण्याः मुखच्छाया मलिना भवति। तेन किम्? सः यदि नववञ्जुलस्य मञ्जरीं हस्ते वलयीकुर्वाणः, क्रीडां कुर्वाणः गच्छति चेत् गच्छेन्नाम, तेन अस्याः मुखम किमर्थम मलिनम भवति? अगर कोई नायक जा रहा है तो जाए अपनी प्रसन्नता से, इसको क्यों देख करके दुख हो रहा है? तदा वृत्तान्तः, वृत्तान्तस्य ज्ञानम आवश्यकम भवति, है ना? वृत्तान्तस्य ज्ञानं विना व्यङ्ग्यार्थस्य प्रकरणस्य ज्ञानं विना व्यङ्ग्यार्थस्य ज्ञानं न भवति। तो अत्र भवन्तः प्रकरणं जानन्ति, है ना? वयम् अत्र प्रकरणं विद्मः। प्रकरणं किमस्ति? इयं संकेतस्थानं संकेतकालं च दत्तवती, कि तुम यहाँ पर हमसे मिलने के लिए इतने बजे आना। संकेतस्थानं दत्त्वापि इयं तत्र उपस्थातुं विस्मृतवती, अतः नायकश्च तत् स्थानं प्राप्तवान्। तस्मात् स्थानात् पुनरावर्तमानं नायकं दृष्ट्वा इदानीम् अस्याम् आत्मग्लानिः काचित् जायते, यद अहम मया एव संकेतः दत्तः, मैंने ही समय दिया था, मैंने ही स्थान बताया था, फिर भी मैं उस जगह पर नहीं पहुंच पाई। ऐसा अगर ये बोलता तो मैं कह सकती थी कि नहीं नहीं भैया, तुमने जो टाइम दिया था वो हमारे आने के लिए अनुकूल नहीं था, हम कैसे आ सकते थे, हमने तो मना किया था इस समय मत बुलाओ हमको। परंतु तथा नास्ति, अहमेव संकेत स्थानं दत्तवती, अहमेव संकेतकालं दत्तवती, तथापि गन्तुं नाशक्नवम् इति खेदस्य कारणम् अस्ति। तेन अस्याः नायिकायाः मुखच्छाया मलिना भवति। तो एवं अत्र अन्वयं पश्यन्तु। इदानीं दण्डान्वयम्। नववञ्जुलमञ्जरी सनाथकरं ग्रामतरुणं पश्यन्त्याः तरुण्याः मुहुः पश्यन्त्याः तरुण्याः मुखच्छाया नितरां मलिना भवति। थोड़ी बहुत मलिन हुई है क्या? नहीं नहीं भाई, अतिशयेन मलिना भवति। नितराम इति विशेषणम् अस्ति खलु, अतिशयेन एकदम बहुत मलिन हो गई है बेचारी, इसको इतना दुख हो रहा है कि इदानीं किमहं करोमि। वस्तुतः दुःखं किमर्थं भवति? असौ नायकः ग्रामतरुणः अस्ति। अत्र एकः इतोपि व्यङ्ग्यार्थः अस्ति। ग्रामे एक एव तरुणः जनः अस्ति, अन्ये सर्वेपि वृद्धाः। इदानीम् अहम् अनेन सह मिथ्यावचनम् अकार्षम्, अतः अयं मयि पुनः अनुग्रहं न करिष्यति। मादृशाः अनेकाः स्त्रियः
हाँ? अस्य प्रतीक्षायां सन्ति, अयं सकृदेव अनुग्रहं करोति, मया अस्य अयम् अवसरः, अस्य अनुग्रहावसरः मया त्यक्तः मम विस्मृतेर्कारणात्, अस्तु इदं तत्र दुःखकारणम् अधिकम् अस्ति। नितरां मालिन्यं किमर्थं जायते मुखे, तो नितरां मालिन्यस्य इदं कारणमस्तु। अब मौका मिलने वाला नहीं है, क्योंकि गांव में एक ही तरुण है और ये भी आज हमने क्या कर दिया, इसको गुस्सा कर दिया। अब तो हम जब भी इससे कहेंगे मिलने के लिए, क्या बोलेगा कि तुम तो खोटो बोलो छो तुम्हें बहु। हाँ, अस्तु। इदानीम् अत्र उपपत्तिं दर्शयामः खलु, पश्यामः। अत्र वञ्जुललता गृहे दत्तसङ्केता नागता इति व्यङ्ग्यस्य स्वरूपमस्ति। इति वस्तु व्यज्यते, यहाँ पर ये वस्तु व्यंग्य हो रही है। नायिका का मुख जो है वो क्यों हुआ मलिन, क्योंकि नायिका में ये ज्ञान हो रहा है। अस्तु, अस्तु एकम् इतोपि मया तत्र विस्मृतं, तत् पश्यन्तु। नवमञ्जुलमञ्जरी इत्यत्र समासः कः इति समासं वयं ज्ञात्वैव अग्रे गच्छामः। अस्तु, नवं च तद्वञ्जुलं नववञ्जुलम्, अथवा वञ्जुलस्य मञ्जरी वञ्जुलमञ्जरी इति षष्ठी समासः आदौ कर्तव्यः। पुनः तेन सह मञ्जरी पदार्थेन सह नवपदार्थस्य अन्वयः कर्तव्यः। नवाचासौ वञ्जुलमञ्जरी नववञ्जुलमञ्जरी इति कर्मधारयः तदनन्तरं कर्तव्यः। नववञ्जुलमञ्जरी तया सनाथः करः यस्य इति बहुव्रीहि समासः अन्ते। अस्तु, नए अशोक की मंजरी से, अशोक की नई मंजरी से, भले अशोक पुराना हो लेकिन मंजरी नई है, तो नए ये होता है समास में आप किस पदार्थ को कहाँ विशेषण बना रहे हैं। देखो अर्थ कितना बदल जा रहा है। अगर आप नवत्व को वंजुल में विशेषण देंगे तो वो वृक्ष जो है वो नया हो जाएगा, फिर मंजरी कैसी भी हो उसमें, है। लेकिन आप अगर मंजरी में नवत्व को विशेषण देंगे, कर्मधारय करेंगे मंजरी के साथ, तो अर्थ ये होगा कि वंजुल कैसा भी हो लेकिन मंजरी नहीं है। तो एवं तया नववंजुल मंजरिया सनाथः अर्थात युक्तः करः, सनाथ माने युक्त है हाथ जिसका, तादृशः ग्राम तरुणः अस्ति। अस्तु, ग्रामस्य तरुणः ग्राम तरुणः इत्यत्र तु षष्ठी समासः प्रसिद्धः एव। अस्तु, तत्र भवतां समासस्यापि ज्ञानं स्यात्। अस्तु, यत्र यथा यथा अस्माकं पाठः साहित्यस्य काव्यप्रकाशस्य प्रवर्तिष्यते, तदा तथा तथा अस्माकं शाब्दिकमपि यथा योग्यं ज्ञानम् अस्तु भविष्यति। इदानीम् उपपत्तिं पश्यन्तु, कथमत्र मध्यमं काव्यमस्ति। नायिकायाम् इदं ज्ञानं समजनि, इदं ज्ञानं जातं कि हो अहं दत्तसंकेता अस्मि खलु, मया एव अस्मै संकेतः दत्तः कि तुम यहाँ हमसे मिलने आना। तो दत्तसंकेता सती अपि अहं तत्र न आगता, हाँ, वञ्जुललता गृहे न आगता। नायकः कदाचित् वदति, किमर्थं दर्शयति नाम मंजरीं किमर्थं दर्शयति वञ्जुललता मंजरीं, तो कथयति नायकः, पश्यतु इयं मंजरी ततः एव आनीता मया, अस्य प्रमाणमस्ति यत् मम हस्ते इयं मंजरी अस्ति। एतत् किं प्रमापयति, यदहं वञ्जुललता गृहे गतवान् यत् अस्माकं संकेतस्थानम् आसीत्। तो वञ्जुललता गृहे दत्त संकेतापि त्वं न आगता, तुम नहीं आई इति व्यंग्यम अस्ति अत्र। अस्तु, परंतु इदं व्यंग्यम गुणीभूतम् अस्ति, अप्रधानम् अस्ति। गुणीभूतं नाम अप्रधानम्। अस्तु,
गुणी भावः अर्थात् अप्राधान्यम्, उपसर्जनी भावः अर्थात् अप्राधान्यम् इति एते पर्यायशब्दाः सन्ति खलु। एकस्यैव अर्थस्य वाचकाः ये शब्दाः भवन्ति ते पर्यायशब्दाः उच्यन्ते खलु। पर्यायवाची शब्द बोलते हो ना आप लोग, हमारे हिंदी में बोलते हैं पर्यायवाची। पर्यायो नाम तस्यैव अर्थस्य कश्चित् भिन्नः भिन्नं स्वरूपं, परन्तु अर्थः स हमारे एव भवति। हाँ वदन्तु। गुजराती में समानार्थी शब्द। हाँ समानार्थी शब्द सत्यं, परंतु तथापि कश्चन पर्यायः तत्र भिद्यते। कुछ कुछ भेद होता है, छोटा छोटा विशेषण का भेद होता है, ठीक है। हाँ। यथा पिनाकी शब्दस्य अर्थः, कपाली शब्दस्य अर्थः शिव एव, परन्तु उभयत्र एकत्र रमण्य उपादेयः शिवः पिनाकी शब्दस्य अर्थः, अपरत्र कपाली शब्दस्य अर्थः यः शिवः स तु न तथा उपादेयः, हाँ जुगुप्सितः अर्थः अस्ति। तो एवं एकः अर्थोऽपि सन् प्रकारभेदेन भेदं गच्छत्येव। अस्तु।